चंद्रमस आयतनं वेद आयतनवान् भवति अपो वै चंद्रमस आयतनं आयतनवान् भवति एवं वेद आयतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतन आयतनवान् भवति नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद भवति पर्जन्या वा अपामायतन भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनवान् भवति एवं वेद योऽप्सनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रतिष्ठितायिने नमो वयं वै श्रवणाय कुर्महे कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कामाय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः।